वैश्य उवाच समाधिर्नाम वैश्योहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः वैश्य उवाच समाधिर्नाम वैश्योहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहि नश्चधनेयदारे पुत्रे राधाय मेधनम् दुखी निरस्तस्चाप्तबंधुभि विहि नश्चधनेयदारे पुत्रे राधाय मेधनम् दुखी निरस्तस्चाप्तबंधुभि सोऽहन्न पुत्राणां कुशला कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः सोऽहन्न पुत्राणां कुशला कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः तेषां गृहे क्षेममक्षेमं किन्नु तेषां गृहे क्षेममक्षेमं किन् साम्प्रतम् कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन् सुताः कथं ते किन्नुसद्वृत्ता दुर्वृत्ता किन्नु मे सुता राजो वाच यैर निरस्तो भवालुब्धै पुत्रदारादि बिरधनैहि राजो वाच यैर निरस्तो भवालुब्धै पुत्रदारादि बिरधनैहि तेषु किं भवत स्नेह मनुबद्नाति मानसम् तेशु किंवतस्नेह मनुवद्नाति मानसम्